नमोस्तु विद्या गणपतये। अहमस्मि कमलकान्तः। मूलतः हिमाचलप्रदेशस्य सोलनजनपदात् अस्मि। मया स्वस्य ज्योतिषाचार्यस्य अध्ययनं राजीवगान्धीपरिसरात् शृङ्गेरीस्थात् कृतमस्ति। तदनन्तरं मया UGC नेट् JRF प्राप्तमस्ति। ततः हिमाचलप्रदेशस्थ केन्द्रीयविश्वविद्यालये एकं वर्षं, पुनश्च सनातनधर्म आदर्श महाविद्यालय यः डोघी उनायां हिमाचलप्रदेशे वर्तते, तत्रापि एकं वर्षम् अतिथिप्राध्यापकरूपेण अध्यापितं वर्तते। अध्यापनकाले ततश्च इदानीं पर्यन्तं मम अध्ययनम् अनुसन्धानं वा अस्मिन् विषये भवति यत् ज्योतिषस्य निहितं ज्ञानं पुनश्च आयुर्वेदम् अनयोः मध्ये किं सामञ्जस्यम् अस्ति। वयं पश्यामः, बहवः जनाः केवलं दैवज्ञस्य पार्श्वे स्वस्य भविष्यस्य ज्ञानाय गच्छन्ति, किन्तु ज्योतिषं तावन्मात्रं नास्ति। वयं जानीमः, अस्य गणितस्कन्धः, होरास्कन्धः, संहितास्कन्धः, स्कन्धत्रयमपि अत्यन्तं वैज्ञानिकं वर्तते। अद्यत्वे वयं पश्यामः, सर्वेपि जनाः निस्सन्तानत्वं पुनश्च बहवः तु गर्भपातदृष्ट्या अपि चिन्तिताः भवन्ति। अतः ज्योतिषशास्त्रम् अस्मिन् विषये किं कर्तुं शक्नोति, तद्विषये किञ्चित् सन्दृशामः। अस्माकं पार्श्वे गर्भस्थाः मासानाम् अधिपाः उक्ताः सन्ति। इत्युक्ते गर्भकालः यः भवति तत्र अस्माभिः कथम् अग्रे गन्तव्यमस्ति, सर्वेषु मासेषु किं करणीयम् अस्ति, कियत् अवधानं दातव्यमस्ति, पुनः तत्र ग्रहाणां किं योगदानम् अस्ति, अस्माकं दिनचरी कथं भवतु, एतत् सर्वम् अपि अस्माकं ज्योतिषशास्त्रे उक्तं वर्तते। यथा बृहज्जातके निषेकाध्याये इदं पद्यं वर्तते, वयं पश्यामः। कललघनाङ्कुरास्थि चर्माङ्गजचेतनदाः सितकुज जीव सूर्य चन्द्रार्की बुधाः परतः उदयपचन्द्र सूर्यनाथाः क्रमशो गदिता भवति शुभाशुभं च मासाधिपतेः सदृशम् इत्युक्तमस्ति। अत्र किम् उक्तम्? अत्र गर्भस्य मासानुक्रमेण तस्य अधिपाः उक्ताः। अत्र विज्ञानं किमस्ति? अत्र पश्यामः, प्रथममासः तस्य संज्ञा दत्ता अस्ति कलल। प्रथममासे शुक्रशोणितयोः मेलनेन कललं द्रवीभूतं भवति। पुनश्च वयं जानीमः यत् गर्भे एकं यथा पुष्पं भवति तस्य पुष्पवत् तत् कललं तस्मिन् पुष्पे गच्छति, सुरक्षितं भवति। अतः एका यात्रा भवति प्रथममासे। अतः बहुधा प्रथममासे एव गर्भपातस्य कारणं भवति, यतोहि तद् गमनवेलायां पुष्पे स्थितवेलायाम् अस्माकं दिनचरी कथं भवति, गमनागमनम् अस्माकं कथं भवति, गर्भिण्याः कथं भवति, तदनुसारं सर्वं परिवर्तितं भवति। पुनश्च कलल इति संज्ञा, तस्य अधिपाः अपि उक्ताः। सित शुक्रः, शुक्रः रुधिरेण साकं तत्र तस्य कललस्य द्रवीभूतस्य निर्माणं करोति। पुनः यथा मया पूर्वमुक्तं, तस्य एका यात्रा भवति। गर्भे अपि गर्भाशयः सुदीर्घः भवति। तत्र निश्चितं स्थानमस्ति यत्र तेन गन्तव्यमस्ति। प्रथममासे तस्य गमनं भवति। अनन्तरं घन, द्वितीयमासस्य संज्ञा घन इति उक्तं। तस्य अधिपः कुजः, मङ्गलः भवति। कुजः तद् द्रवीभूतस्य घनत्वम् आनयति। पुनः कुजस्य प्रकृतिं वयं जानीमः, अतः तदनुसारं सः कुजः तस्य घनत्वम् आनयति, घनं करोति। पुनः अग्रिमम् अस्ति अंकुर। तृतीयमासे तस्य अधिपः जीवः, गुरुः। इदानीं तृतीयमासे अंकुरः नाम हस्तपादादिकानाम् अंकुरणं भवति।
तृतीयमासस्य अधिपः गुरुः अस्ति। तृतीयमासे एव वयं जानीमः, तृतीयमासे तृतीयमासस्य अन्ते अल्ट्रासौण्ड् भवति। आधुनिकं विज्ञानं तदा एव ज्ञानं करोति यत् गर्भस्थः सुरक्षितः अस्ति, तस्य निर्माणप्रक्रिया सम्यक्तया जायमाना अस्ति न वा। अतः अत्रापि तस्य संज्ञा अंकुर इत्युक्तम्। अंकुरितानि भवन्ति तदा। पुनः अस्थि, इदानीम् अङ्गानि अंकुरितानि, अग्रे अस्थि इति संज्ञा, अस्थीनां निर्माणं भवति, मज्जायाः निर्माणं भवति। पुनः चतुर्थमासस्य अधिपः सूर्यः। इदानीं सर्वे अपि बालाः अपि जानन्ति सूर्यः इति विटामिन् डी इत्यस्य स्रोतः अस्ति। पुनः अस्थीनां कृते अपि तदेव आवश्यकम् अस्ति। चतुर्थमासस्य संज्ञा अपि तदेव अस्ति, तस्य अधिपः अपि तदेव। अतः अत्रापि आधुनिकं विज्ञानं यद् अङ्गीकरोति तस्य सामञ्जस्यम् अत्रापि अस्ति। अग्रे चर्म, पंचम मासस्य संज्ञा अस्ति चर्म। इदानीं तत्र त्वक् निर्माणं भवति, तस्य अधिपः अस्ति चन्द्रः। अग्रे अङ्गज इति संज्ञा अस्ति। अङ्गज इत्युक्ते अङ्गजानि, अङ्गानि तु पूर्वम्, अंकुर अत्र जातानि, अङ्गजानि कानि, नखरोमादीनि, तेषां निर्माणं भवति। तस्य अधिपः कः? अर्की इत्युक्ते शनिः अस्ति। अङ्गजानां नखरोमाणाम् अधिपः शनिः अस्ति। शनिः तेषां निर्माणे सहायकः अस्ति। अग्रे गच्छामः। चेतनदाः। इदानीम् अस्माकं गर्भस्थस्य शरीरनिर्माणं जातम्, अङ्गानां निर्माणं जातं, पुनः अग्रे अङ्गजानां निर्माणं जातं, नखरोमाणां निर्माणं जातं। ततः अग्रे इदानीं किम् आवश्यकं? चैतन्यम् आवश्यकं। चैतन्यदायकः बुधः अत्र उक्तः अस्ति। एवम् अत्र पर्यन्तं, बुधपर्यन्तं गर्भस्थस्य पूर्णनिर्माणं समाप्तं भवति। चैतन्यमपि आगतम् अस्ति। क्रमशः यदि पश्यामः, कललारभ्य चैतन्यपर्यन्तं या निर्माणप्रक्रिया अस्ति ताम एव प्रक्रियाम् आधुनिक चिकित्साशास्त्रे चिकित्सकः परीक्षते। गर्भिणी तत्र गच्छति, तृतीयमासे गच्छति, पञ्चममासे अपि गच्छति, सप्तममासे अपि गच्छति। यतोहि तृतीय, पञ्चम, सप्तम एते मासाः ते सर्वे अपि वदन्ति अतीव आवश्यकाः सन्ति। किमर्थं? तृतीयमासे अंकुरितं भवति अङ्गानि, अंकुरितानि अङ्गानि सन्ति न वा, तत्र समस्या अस्ति, तद् ते पश्यन्ति। पुनः अग्रे अपि पञ्चममासे अपि, तृतीयमासे अंकुरम् अभवत्, पञ्चममासे चर्मादिकं निर्माणं भवति, तदपि ते पश्यन्ति, तस्य निर्माणं सम्यक् अभवत् वा। अग्रे च तथैव चैतन्यम् आगतं वा, तदा ते पुनः पश्यन्ति अस्मिन् गर्भस्थे चैतन्यम् अस्ति न वा। इत्युक्ते अस्माकं पूर्वजाः अल्ट्रासौण्ड् यद् भवति तस्य तु प्रभावः, दुष्प्रभावः अपि भवति। अस्माकं पूर्वजाः पूर्वमेव एतत् विज्ञानं जानन्ति स्म, गर्भस्थस्य विज्ञानं जानन्ति स्म। ग्रामेषु अद्यापि महिलाः स्वयमेव ज्ञानं कुर्वन्ति यत् गर्भस्थस्य पोषणं सम्यक् जायमानम् अस्ति न वा। एतत् सर्वं कथं जातं? ज्योतिषम् अपि अस्ति, अत्र ग्रहाधीनं सर्वम् एतद् उच्यते। पुनश्च चिकित्साशास्त्रम् अपि, आयुर्वेदम् अपि तत्र निहितं भवति। चरकसंहिता, सुश्रुतसंहिता, अनयोः ग्रन्थयोः मध्ये अपि गर्भस्थस्य कृते आहारादिकं, व्यवहारादिकं निर्दिष्टं वर्तते। एतत् सर्वम् आकल्य एव अस्य वयं संरक्षणं कर्तुं शक्नुमः। अग्रे अपि उक्तम् अस्ति, इदानीम् उदयप, चन्द्र, सूर्यनाथाः क्रमशो गदिता। इदानीम् उदयप नाम उदय लग्नं, तस्य अधिपति। उदयप लग्नाधिपः यः भवति सः तत्र अष्टममासस्य अधिपः भवति। अग्रे च चन्द्रः नवममासस्य अधिपः चन्द्रः भवति। एवमेव दशममासस्य अधिपः सूर्यः भवति। इदानीम् अष्टममासे रसास्वादनं जायते, तस्य अनुभूतिः भवति। पुनः नवममासे उद्वेगः जायते, पुनः शिशु बहिरागन्तुं
इच्छति तथा तस्य प्रतिक्रियाः भवन्ति। नवमो मासः यदा पूर्णः, दशमो मासस्य अधिपः प्रसवः भवति। एवं विज्ञानमस्ति। अग्रे अपि अत्र अनुसन्धानं कर्तुं शक्यते। बहु आवश्यकता अस्ति आधुनिकप्राचीनविज्ञानयोः मिलित्वा अध्ययनस्य। तद् कर्तुं वयम् इच्छामः इत्युक्त्वा एव विरमामि। धन्यवादः।